हिरण्यवर्णां हिरणीं सुवर्णरहितस्वधां चन्द्रां हिरण्मयी लक्ष्मी जातवेदो मवावः त्वाम् आवाहच्छातवेदो लक्ष्मीमपगामिनीः यस्यां विन्देहं ग्रामश्वं त्वां महागङ्गणाधिपतये नमो नमः हिरण्यवर्णान्तकस्नानार्थं समर्पयामि आधो निर्विघ्नसमाप्यतेनः महागङ्गणाधिपतिं देवदप्रियत्यक्तेः कुङ्कुमार्थविलेपनचूर्णार्थकं समर्पयामि महाभारतपतये नमो गणपतये नमो विद्यापतये नमो वेदमहोत्तरे महासिद्धबुद्धिगणाधिपतये नमो नमः परमेश्वरदेवदप्रियत्यक्तेनः कुङ्कुमार्थचन्दनार्थं महागणपतिं देवदगन्धोपसारार्थकस्नानार्थकं विधार्याः श्रीगन्धं चन्धानां विद्यानां मनोहरं विलेपनस्सूरस्यस्तप्रेतिर्भवन्तो महाबलसिद्धिविनायक महागङ्गनाधिपतिं देवदप्रियत्यक्तेः गन्धोपचारार्थस्नानार्थं समर्पयामि आधो निर्विघ्नसमाप्यतेनः भस्मधूलितार्थकस्नानार्थकं निधार्याः ईशानः सर्वविद्वानां ईशानः सर्वभूतानां ब्रह्मणाधिपते ब्रह्मणाधिपतिं ब्रह्मणाः अस्तु सदा शिवो श्रीमहापरमेश्वरदेवदप्रियत्यक्तेः भस्मधूलितस्नानार्थकं महागणपतिं देवतार्पणमस्तु भस्मधूलितस्नानार्थकं महागणपतिं देवतार्पणमस्तु आधो निर्विघ्नसमाप्यतेनः महागणपतिं देवताः जय।